सुहृदः अत्र पाठे उपस्थितानां भवतां सर्वेषां हार्दिकं स्वागतम्। अद्य वयं तद्धितप्रत्ययेषु कांश्चन प्रत्ययान् आदाय अस्मिन् पाठे विचारं विधास्यामः। येषु प्रत्ययेषु अस्माभिः विचारः करिष्यते ते प्रत्ययाः सन्ति मतुप्रत्ययः, इनि प्रत्ययः, ठन् प्रत्ययश्च। सर्वप्रथमं मतुप्रत्ययपरिचयः। मतुप्रत्ययः तद्धितप्रत्ययेषु अन्यतमः वर्तते। अयं प्रत्ययः प्रातिपदिकात् प्रथमाविभक्त्यन्तात् भवति। मतुप्रत्ययः तत् अस्य अथवा तत् अस्मिन् अनयोः अर्थयोः भवति। मतुपि उकारपकारौ इतौ वर्तेते, मत् इति अवशिष्यते। मतुपो मकारस्य वकारः आदेशः अपि यत्र कुत्र भवति। मतुबन्तरूपाणि कीदृशानि भवन्ति इति अत्र विचारयिष्यते। मतुप्रत्ययान्तस्य तद्धितान्तत्वात् प्रातिपदिकसंज्ञा भवति। त्रिषु लिङ्गेषु सर्वासु विभक्तिषु मतुप्रत्ययान्तस्य रूपाणि प्रचलन्ति इति एते विषयाः अस्माभिः अस्मिन् पाठे विचारयिष्यन्ते। तद्धितप्रत्ययेषु अन्यतमो वर्तते अयं मतुप्रत्ययः। भवन्तो जानन्ति यत् तद्धिताः इति अधिकारसूत्रं वर्तते। अस्य सूत्रस्य अधिकारे अष्टाध्याय्याः चतुर्थपञ्चमयोः अध्याययोः ये प्रत्ययाः विहिताः सन्ति ते सर्वे तद्धितसंज्ञकाः भवन्ति। ते प्रत्ययाः सन्ति यूनस्तिः इति सूत्रेण विधीयमानं ति प्रत्ययम् आरभ्य अव्यक्तानुकरणात् द्वयजबरार्धादनितौ डाच् इति सूत्रेण विधीयमान डाच् प्रत्ययान्ताः अण्, ऐ, इय, ठन्, ठक्, ठञ्, स्फक्, फिञ्, ढक्, ढञ्, मतुप्, इनि, विनि, त्व, तल् प्रभृतयः। एते प्रत्ययाः प्रातिपदिकेभ्यः तस्यापत्यं, तत्र भवः, तत आगतः, सोऽस्य निवासः, तत् अस्ति अस्य, तस्य भावः इत्यादिषु तेषु तेषु अर्थेषु विधीयन्ते। एतेषु एव प्रत्ययेषु सन्ति मतुप्, इनिः, ठन्, त्व, तल् एते प्रत्ययाः। इदानीं मतुप्रत्ययः कस्मात् उत्पद्यते इति विचारणीयम्। अयं प्रत्ययः प्रातिपदिकात् प्रथमाविभक्त्यन्तात् उत्पद्यते। मतुप्रत्ययः एवं तदपवादौ इनि ठनौ च एतौ अपि द्वौ प्रथमाविभक्त्यन्तात् प्रातिपदिकात् भवन्ति। विधायकं सूत्रं वर्तते तदस्यास्त्यस्मिन्निति मतुप्। अत्र तत् इत्यस्य अर्थः प्रथमान्तात् समर्थात् प्रातिपदिकात्, तद् अस्य अस्मिन् अर्थे अथवा तद् अस्मिन् अर्थे द्वयोः अर्थयोः मतुप्रत्ययः भवति इति सूत्रस्य अर्थः सम्पद्यते। तत् अस्य अथवा तत् अस्मिन् अनयोः अर्थयोः भवति मतुप्रत्ययः। तद् यथा गावः सन्ति अस्य इत्यस्मिन् अर्थे प्रथमान्तगोशब्दात् मतुपि प्रत्यये कृते गोमान् इति रूपं सिद्ध्यति। तथैव गावः सन्ति अस्मिन् इत्यर्थेपि प्रथमान्तगोशब्दात् मतुपि कृते गोमान् इति रूपं सिद्ध्यति। इदानीम् अनुबन्धविषये विचारणीयं। मतुपि उकारपकारौ इतौ स्तः, अतः तौ लुप्येते, मत् इति अवशिष्यते। यथा प्रथमान्तगोशब्दात् अर्थात गो सु इत्यस्मात् मतुपि प्रत्यये तत्र उकारपकारयोः इत्संज्ञायां लोपे गो सु मत् इति रूपं जातं। मत् इत्यस्य तद्धितत्वात् गो सु मत् इति रूपं तद्धितान्तं जातम्। अतः तद्धितान्तत्वात् प्रातिपदिकसंज्ञायां सुपो धातु प्रातिपदिकयोः इति सूत्रेण सोः लुकि कृते गोमत् इति प्रातिपदिकं जायते। तस्मात् प्रातिपदिकात् त्रिषु लिङ्गेषु सर्वासु विभक्तिषु रूपाणि
प्रचलन्ति। तद् यथा गोमत् इत्यस्य पुल्लिङ्गे रूपाणि दर्श्यन्ते। प्रथमायां त्रिषु वचनेषु क्रमशः गोमान् गोमन्तौ गोमन्तः, द्वितीयायां गोमन्तं गोमन्तौ गोमतः, तृतीयायां गोमता गोमद्भ्यां गोमद्भिः, चतुर्थ्यां गोमते गोमद्भ्यां गोमद्भ्यः, पंचम्यां गोमतः गोमद्भ्यां गोमद्भ्यः, षष्ठ्यां गोमतः गोमतोः गोमतां, सप्तम्यां गोमति गोमतोः गोमत्सु एवं संबोधने हे गोमन् हे गोमन्तौ हे गोमन्तः इति एवं विधानि रूपाणि भवन्ति। स्त्रीलिङ्गे स्त्रीत्वविवक्षायाम् उगिदन्तत्वात् उगितश्च इति सूत्रेण ङीपि प्रत्यये तत्र ईकारशेषे वर्णसम्मेलने गोमती इति रूपं जायते। तस्य नदी शब्दवत् रूपाणि भवन्ति सर्वासु विभक्तिषु। तद् यथा प्रथमायां त्रिषु वचनेषु क्रमशः गोमती गोमत्यौ गोमत्यः एवं द्वितीयायां गोमतीं गोमत्यौ गोमतीः, तृतीयायां गोमत्या गोमतीभ्यां गोमतीभिः, चतुर्थ्यां गोमत्यै गोमतीभ्यां गोमतीभ्यः, पंचम्यां गोमत्याः गोमतीभ्यां गोमतीभ्यः, षष्ठ्यां गोमत्याः गोमत्योः गोमतीनां, सप्तम्यां गोमत्यां गोमत्योः गोमतीषु एवं संबोधने हे गोमती हे गोमत्यौ हे गोमत्यः इति। एवमेव गोमत् शब्दस्य नपुंसकलिङ्गे अपि रूपाणि ज्ञातव्यानि। तद्यथा प्रथमायां गोमत् गोमती गोमन्ति, द्वितीयायां पुनरपि गोमत् गोमती गोमन्ति, तृतीयायां गोमता गोमद्भ्यां गोमद्भिः, चतुर्थ्यां गोमते गोमद्भ्यां गोमद्भ्यः, पंचम्यां गोमतः गोमद्भ्यां गोमद्भ्यः, षष्ठ्यां गोमतः गोमतोः गोमतां, सप्तम्यां गोमती गोमतोः गोमत्सु संबोधने हे गोमत् हे गोमती हे गोमन्ति। एवं सर्वेषाम् एव मतुबन्तशब्दानां रूपाणि त्रिषु लिङ्गेषु सर्वासु विभक्तिषु भवन्ति इति ज्ञेयम्। प्रथमान्त प्रातिपदिकात् मतुपि प्रत्यये कृते सति यादृशानि प्रातिपदिकरूपाणि निष्पद्यन्ते तानि उदाहरणरूपेण ज्ञातव्यानि। तद्यथा शक्ति इति प्रातिपदिकात् मतुपि नपुंसकलिङ्गे शक्तिमत्, पुल्लिङ्गे शक्तिमान्, स्त्रीलिङ्गे शक्तिमती इति प्रथमायाम् एकवचने रूपम् उक्तम्। एवं भक्तिशब्दात् मतुपि क्रमशः नपुंसकलिङ्गे पुल्लिङ्गे स्त्रीलिङ्गे च भक्तिमत् भक्तिमान् भक्तिमती इति रूपाणि। मतिशब्दात् मतुपि प्रत्यये मतिमत् मतिमान् मतिमती, श्रीशब्दात् मतुपि श्रीमत् श्रीमान् श्रीमती। एवं धीशब्दात् मतुपि धीमत् धीमान् धीमती, बुद्धिशब्दात् मतुपि बुद्धिमत् बुद्धिमान् बुद्धिमती, हविष् शब्दात् मतुपि हविष्मत् हविष्मान् हविष्मती, धनुष शब्दात् मतुपि धनुष्मत् धनुष्मान् धनुष्मती, चक्षुष शब्दात् मतुपि चक्षुष्मत् चक्षुष्मान् चक्षुष्मती इति रूपाणि भवन्ति। एवमेव हनु शब्दात् मतुपि हनुमत् हनुमान् हनुमति, मधु शब्दात् मतुपि मधुमत् मधुमान् मधुमती, विद्वस् शब्दात् मतुपि विदुष्मत् विदुष्मान् विदुष्मती इत्येवं प्रकारेण रूपाणि भवन्ति। विद्वस् शब्द विषये विशेषः वसोः संप्रसारणम् इति सूत्रेण वसोः प्रत्ययस्य संप्रसारणे कृते उस् इति रूपं जायते। उकारात् इणः परस्य प्रत्ययावयव सकारस्य षत्वे विदुष् इति रूपं भवति। मतुपो मकारस्य वकारः आदेशः कुत्र कुत्र भवति इत्यस्मिन् विषये ज्ञातव्यम्। अकारान्तात् मकारान्तात्, अकारोपधात् मकारोपधात्, झयन्ताच्च प्रातिपदिकात् परस्य मतुपो मकारस्य वकारः आदेशो भवति। सूत्रं वर्तते मादुपधायाश्च मतोर्वो यवादिभ्यः इति झयः इति च। तद्यथा रूपाणि ज्ञानशब्दात् मतुपि मकारस्य वकारे नपुंसकलिङ्गे पुल्लिङ्गे स्त्रीलिङ्गे च क्रमशः रूपाणि प्रथमायाम् एकवचने एवं भवन्ति। ज्ञानवत् ज्ञानवान् ज्ञानवती। एवं गुणशब्दात् मतुपि मकारस्य वकारे गुणवत् गुणवान् गुणवती। श्रद्धाशब्दात् मतुपि मकारस्य वकारे श्रद्धावत् श्रद्धावान् श्रद्धावती। लज्जाशब्दात् मतुपि मकारस्य वकारे
लज्जावत् लज्जावान् लज्जावती। इदं शब्दात् मतुपि मकारस्य वकारे इदंवत् इदंवान् इदंवति। किं शब्दात् मतुपि मकारस्य वकारे किंवत् किंवान् किंवति। अहं शब्दात् मतुपि मकारस्य वकारे अहंवत् अहंवान् अहंवति इति रूपाणि भवन्ति। एवं उदक शब्दस्य उदन् आदेशो भवति, अतः मतुपि प्रत्यये मकारस्य वकारे आदेशे उदन्वान् इति पुल्लिङ्गे रूपं जायते। यशस् शब्दात् मतुपि मकारस्य वकारे यशस्वत् यशस्वान् यशस्वति इति त्रिषु लिङ्गेषु रूपाणि। सरस् शब्दात् मतुपि मकारस्य वकारे सरस्वत् सरस्वान् सरस्वती। मनस् शब्दात् मतुपि मकारस्य वकारे मनस्वत् मनस्वान् मनस्वती। राजन् शब्दात् मतुपि मकारस्य वकारे राजन्वत् राजन्वान् राजन्वति। अत्र विशेषः राजन्वान् सौराज्ये इति सूत्रेण नकारस्य लोपो न भवति। लक्ष्मी इति मकारोपधं प्रातिपदिकं वर्तते, अस्मात् मतुपि मकारस्य वकारे लक्ष्मीवत् लक्ष्मीवान् लक्ष्मीवती इति रूपाणि। एवं विद्युत् इति झयन्तं प्रातिपदिकं वर्तते, अस्मात् मतुपि मकारस्य वकारे विद्युत्वान् विद्युत्वत् विद्युत्वान् विद्युत्वती इति रूपाणि भवन्ति। इदानीं कुत्र कुत्र मतुपः मकारस्य वकारो न भवति इति ज्ञातव्यम्। यवादिभ्यः परस्य मतुपो मकारस्य वकारो न भवति। यवादयः सन्ति यव ऊर्मि भूमि कृमि वशा द्राक्षा हरित् ककुद् मरुत् गरुत् इक्षु द्रु मधु इत्यादयः शब्दाः। एते शब्दाः यवादिगणपठिताः सन्ति, अतः एभ्यः परस्य मतुपो मकारस्य वकारो न भवति अयवादिभ्यः इति सूत्रे निषेधात्। तद्यथा यवशब्दात् मतुपि त्रिषु लिङ्गेषु क्रमशः यवमत् यवमान् यवमति इति रूपं। भूमिशब्दात् मतुपि भूमिमत् भूमिमान् भूमिमति इति रूपं। ककुद् शब्दात् मतुपि ककुद्मत् ककुद्मान् ककुद्मति। गरुत् शब्दात् मतुपि गरुत्मत् गरुत्मान् गरुत्मति। मधु शब्दात् मतुपि मधुमत् मधुमान् मधुमति इति रूपाणि भवन्ति। मतुपः अपवादः इनि प्रत्ययः ठन् प्रत्ययश्च। अदन्तात् अर्थात् ह्रस्वाकारान्त प्रातिपदिकात् मतुपः एव अर्थे इनि ठनौ अपि प्रत्ययो भवतः। पक्षे मतुप् अपि भवति। इनि प्रत्यये इन् इति अवशिष्यते, अर्थात् नकारस्य इत्संज्ञा लोपो भवति। एवं ठनि प्रत्यये अपि नकारस्य इत्संज्ञायां लोपे ठस्य इकादेशे तयोः परतः प्रातिपदिकान्तस्य अकारस्य यस्यति च इति लोपो भवति। ततो वर्णसम्मेलने रूपं सिद्ध्यति। तद्यथा उदाहरणानि। धनशब्दात् अकारान्तात् मतुप् इन् ठन् एते त्रयः प्रत्ययाः भवन्ति। क्रमशः रूपाणि मतुपि धनवान् इनौ धनी ठनि धनिकः। एवं बलशब्दात् मतुपि इनि ठनि च क्रमशः बलवान् बली बलिकः इति रूपाणि। श्रमशब्दात् मतुपि इनि ठनि च श्रमवान् श्रमी श्रमिकः इति रूपाणि। एवं गुणशब्दात् मतुपि इनि ठनि च क्रमशः गुणवान् गुणी गुणिकः। क्रमशब्दात् मतुपि इनि ठनि च क्रमवान् क्रमी क्रमिकः इति रूपाणि। एवं शीलशब्दात् मतुपि इनि ठनि च शीलवान् शीली शीलिकः इति रूपाणि। ज्ञानशब्दात् मतुपि इनि ठनि च ज्ञानवान् ज्ञानी ज्ञानिकः इति रूपाणि भवन्ति। गुणवाचिनो ये रसादयः शब्दाः सन्ति तेभ्यो मतुप् एव भवति, इनि ठनौ न भवतः। गुणवाचिनो ये रसादयः शब्दाः सन्ति ते सन्ति रस रूप वर्ण गंध स्पर्श शब्द स्नेह भाव एते। एभ्यः अदन्तेभ्योऽपि इनि ठनौ प्रत्ययौ न भवतः, किन्तु मतुप् एव भवति। यतो हि रसादिभ्यश्च इति सूत्रेण विशिष्य मतुपो विधानं वर्तते। अतः एतेषां रूपाणि
नपुंसकलिंगे पुल्लिंगे स्त्रीलिंगे च प्रथमायाम् एकवचने उच्यन्ते। रसशब्दात् मतुपि रसवत् रसवान् रसवती इति रूपाणि। रूपशब्दात् मतुपि रूपवत् रूपवान् रूपवती इति रूपाणि। वर्णशब्दात् मतुपि वर्णवत् वर्णवान् वर्णवती। गन्धशब्दात् मतुपि गन्धवत् गन्धवान् गन्धवती। स्नेहशब्दात् मतुपि स्नेहवत् स्नेहवान् स्नेहवती इति रूपाणि। ब्रीहियादिभ्यः इनि ठनौ प्रत्ययो भवतः। ब्रीहियादिभ्यश्च इति सूत्रेण वीणा वडवा बलाका पताका वर्मन् शर्मन् शिखा माला संज्ञा एभ्यः इनिः प्रत्ययो भवति। यव खल नौ कुमारी एभ्यः इकः अर्थात् ठन् प्रत्ययो भवति। एभ्यः ये अन्ये शब्दाः ब्रीहियादयः सन्ति तेभ्यः अर्थात् व्रीहि माया शाला केका अष्टका चर्मन् दंष्ट्रा एभ्यः इनि ठनौ उभौ अपि प्रत्ययो भवतः। तद्यथा शिखा शब्दात् इनि प्रत्यये त्रिषु लिंगेषु क्रमशः रूपाणि नपुंसकलिंगे शिखि पुल्लिंगे शिखी स्त्रीलिंगे शिखिनी। एवं माला शब्दात् इनि प्रत्यये माली माली मालिनी इति रूपाणि। संज्ञा शब्दात् इनि प्रत्यये संज्ञि संज्ञी संज्ञिनी इति रूपाणि। नौ शब्दात् ठनि अर्थात् इक प्रत्यये नाविकं नाविकः नाविकी इति रूपाणि। व्रीहि शब्दात् इनि ठनोः प्रत्यययोः क्रमशः व्रीहि व्रीहिकं नपुंसकलिंगे व्रीहि व्रीहिकः इति पुल्लिंगे व्रीहिणी व्रीहिकी इति स्त्रीलिंगे च रूपाणि भवन्ति। एवं माया शब्दात् इनि ठनोः प्रत्यययोः क्रमशः नपुंसकलिंगे मायि मायिकं पुल्लिंगे मायी मायिकः स्त्रीलिंगे मायिनी मायिकी इति रूपाणि भवन्ति। तुन्दादिगण पठिताः ये शब्दाः सन्ति तुन्द उदर पिचंड यव व्रीहि स्वांगवाचकाः अर्थात् प्राण्यंगवाचकाः शब्दाः एभ्यः शब्देभ्यः मतु प्रत्ययोपि भवति। इनि ठनौ अपि प्रत्ययो भवतः किंच इलच् प्रत्ययोपि भवति। एवं चत्वारः प्रत्ययाः भवन्ति। सर्वेषां प्रत्ययानां केवलं पुल्लिंगे एव अत्र रूपाणि दर्श्यन्ते। तद्यथा तुन्द शब्दात् इलचि तुन्दिलः इनौ तुन्दी इके तुन्दिकः मतुपि तुन्दवान् इति रूपाणि। उदर शब्दात् इलचि उदरिलः इनौ उदरी इके उदरिकः मतुपि उदरवान् इति रूपाणि। यव शब्दात् इलचि यविलः इनौ यवी इके यविकः मतुपि यवमान् इति रूपाणि। एवं कर्ण शब्दात् इलचि कर्णिलः इनौ कर्णी इके कर्णिकः मतुपि कर्णवान् इत्येवं विधानि रूपाणि भवन्ति। मतुपः अर्थे केचन अतिप्रसिद्धाः ये अन्ये प्रत्ययाः सन्ति तेपि इदानीम् उदाहरणरूपेण अत्र प्रदर्श्यन्ते। तत्र असन्त प्रातिपदिकात् माया मेधा स्रज एभ्यश्च प्रातिपदिकात् विनिः प्रत्ययोपि भवति। अस् माया मेधा स्रजो विनिः इति सूत्रेण। उदाहरणानि यशस् इति असन्तात् विनि प्रत्यये यशस्वी इति पुल्लिंगे रूपम् अत्र भत्वात् रुत्वं न भवति। एवं तपस् शब्दात् विनि प्रत्यये तपस्वी इति पुल्लिंगे रूपम् अत्रापि भत्वात् रुत्वाभावः। मनस् शब्दात् विनौ मनस्वी इति रूपं भत्वात् रुत्वाभावः। ओजस् शब्दात् विनौ ओजस्वी इति पुल्लिंगे रूपम् अत्रापि भत्वात् रुत्वाभावः। माया शब्दात् विनि प्रत्यये मायावी। मेधा शब्दात् विनि प्रत्यये मेधावी। स्रज शब्दात् विनि प्रत्यये श्रग्वी अत्र जकारस्य कुत्वं गकारो भवति। अन्येषां प्रत्ययानां रूपाणि तु पूर्वमेव उक्तानि। एवमेव लोमादिगण पठितेभ्यः अर्थात् लोमन् रोमन् बभ्रु हरि गिरि कर्क कपि मुनि तरु एभ्यः शब्देभ्यः मतुपः अर्थे शः प्रत्ययो भवति। पामादिगण पठितेभ्यः अर्थात् पामन् वामन् वेमन् हेमन् श्लेष्मन् बलि सामन् ऊष्मन् अंग इत्यादिभ्यः शब्देभ्यः
मतुपः अर्थे नः प्रत्ययो भवति। किंच पिच्छादिभ्यः अर्थात पिच्छा, उरस, ध्रुवक, जटा, वर्ण, उदक, पंक, प्रज्ञा इत्यादिभ्यः शब्देभ्यः मतुपः अर्थे इलच् प्रत्ययोपि भवति। सूत्रं वर्तते लोमादि पामादि पिच्छादिभ्यः शनेलचः इति। तद्यथा उदाहरणानि लोमन शब्दात् श प्रत्यये लोमशः इति रूपम्, अत्र नकारस्य लोपो भवति। रोमन शब्दात् श प्रत्यये रोमशः, न लोपो भवति। गिरि शब्दात् श प्रत्यये गिरिशः, कपि शब्दात् श प्रत्यये कपिशः इति श प्रत्ययान्तानां रूपाणि उक्तानि। एवं पामन शब्दात् न प्रत्यये पामनः, अत्रापि पामन शब्दस्य नकार लोपो भवति। वामन शब्दात् न प्रत्यये वामनः, अत्रापि वामन शब्दस्य नकार लोपो भवति। वलि शब्दात् न प्रत्यये वलिनः, अंग शब्दात् न प्रत्यये स्त्रीलिंगे अंगना इति रूपं भवति। अयं न प्रत्ययः कल्याणे अर्थे विहितः, अतः कल्याणानि अंगानि सन्ति अस्याः सा अंगना इति व्युत्पत्तिर्भवति। पिच्छादिभ्यः इलच् प्रत्ययो भवति। उदाहरणानि पिच्छा शब्दात् इलचि पिच्छिलः, पिच्छा शब्दस्य आकार लोपोत्र भवति। उरस् शब्दात् इलचि उरसिलः, जटा शब्दात् इलचि जटिलः, अत्रापि जटा शब्दस्य आकार लोपो भवति। एवमेव ऊष, सुषि, मुष्क, मधु, ख, मुख, कुंज, नग, पांशु, पांडु इत्यादि शब्देभ्यो रः प्रत्ययो भवति। विधायकं वचनं वर्तते ऊष, सुषि, मुष्क, मधु, रः इति सूत्रं। रौ प्रकरणे ख, मुख, कुंजरेभ्य उपसंख्यानम् इति वार्तिकं। नग, पांशु, पांडुभ्यश्च इति वार्तिकं च। तद्यथा उदाहरणानि ऊष शब्दात् र प्रत्यये ऊषरः इति पुल्लिंगे रूपम्। एवं मधु शब्दात् र प्रत्यये मधुरः, ख शब्दात् र प्रत्यये खरः, मुख शब्दात् र प्रत्यये मुखरः, कुंज शब्दात् र प्रत्यये कुंजरः, नग शब्दात् र प्रत्यये नगरं, पांसु शब्दात् र प्रत्यये पांसुरः, पांडु शब्दात् र प्रत्यये पांडुरः इत्येतानि रूपाणि भवन्ति। एवमेव केश, मणि, हिरण्य, अर्णस्, गांडी, अजग इत्यादि शब्देभ्यः वः प्रत्ययोपि मतुपः अर्थे भवति। विधायकं सूत्रं वर्तते केशाद् वोन्यतरस्यां गांड्यजगात् संज्ञायाम् इति। अन्येभ्योऽपि दृश्यते अर्णसो लोपश्च इति वार्तिके च। तद्यथा केश शब्दात् व प्रत्यये केशवः, इनि प्रत्यये केशी, ठन् प्रत्यये केशिकः, मतु प्रत्यये च केशवान् इति रूपं भवति। मणि शब्दात् व प्रत्यये मणिवः इति रूपम्। एवं हिरण्य शब्दात् व प्रत्यये हिरण्यवः इति रूपं भवति। अर्णस् शब्दात् व प्रत्यये सकारलोपे अर्णवः इति रूपं भवति। गांडी शब्दात् व प्रत्यये नपुंसकलिंगे गांडीवम् इति रूपं भवति। अजग शब्दात् व प्रत्यये नपुंसकलिंगे अजगवम् इति रूपं भवति। एवमेव रजस्, कृषि, आसुति, परिषद, दंत, शिखा इत्यादि शब्देभ्यः मत्वर्थे वलच् अर्थात वलः प्रत्ययोपि भवति। रजः, कृष्यासुति, परिषदो वलच् दंत शिखात् संज्ञायाम् इति सूत्राभ्याम्। तद्यथा उदाहरणानि रजस् शब्दात् वलचि प्रत्यये स्त्रीलिंगे रजस्वला इति रूपं। कृषि शब्दात् वलचि प्रत्यये इकारस्य दीर्घे पुल्लिंगे कृषिवलः इति रूपं। दंत शब्दात् वलचि अकारस्य दीर्घे आकारे दंतावलः इति रूपं। शिखा शब्दात् वलचि शिखावलः इति रूपं भवति। मित्राणि, एवं प्रकारेण अस्मिन् पाठे अस्माभिर्ज्ञातं यत् मतु प्रत्ययः कस्मात् प्रातिपदिकात् भवति, अयं प्रत्ययः कस्मिन् कस्मिन् अर्थे भवति, प्रत्ययेऽस्मिन् अनुबन्धाः के सन्ति, मतु प्रत्ययान्त शब्दस्य रूपाणि त्रिषु लिंगेषु सर्वासु च विभक्तिषु कथं भवन्ति, किंच मतुपः अर्थे इनि ठनौ प्रत्ययौ केभ्यः केभ्यः प्रातिपदिकेभ्यो भवतः तेषां रूपाणि कीदृशानि भवन्ति, मत्वर्थे
ये केचन अन्ये प्रसिद्धाः प्रत्ययाः सन्ति तेपि सोदाहरणम् अस्माभिः अत्र पाठे प्रदर्शिताः। एतस्य आधारेण अस्माभिः अन्येभ्योऽपि प्रातिपदिकेभ्यः मतुवन्तस्य इनि प्रत्ययान्तस्य अन्यप्रत्ययान्तस्य च रूपाणि ऊहितुं शक्यन्ते। अस्मिन् पाठे एतावदेव। अलम्। नमो नमः।